कीटाः पतङ्गाः मशकाश्च वृक्षाः जले स्थले ये निवसन्ति जीवाः दृष्ट्वा प्रदीपं न च जन्मभाजाः सुखिनः भवन्तु श्वपचाहि विप्राः कीटाः पतङ्गाः मशकाश्च वृक्षाः जले स्थले ये निवसन्ति जीवाः दृष्ट्वा प्रदीपं न च जन्मभाजाः सुखिनः भवन्तु श्वपचाहि विप्राः कीटाः पतङ्गाः मशकाश्च वृक्षाः जले स्थले ये निवसन्ति जीवाः दृष्ट्वा प्रदीपं न च जन्मभाजाः सुखिनः भवन्तु श्वपचाहि विप्राः